अचीर्तनां मूर्तनां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सुदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवोवयोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः इति पितृस्तोत्र समाप्त। अचीर्तनां मूर्तनां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सुदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवोवयोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः इति पितृस्तोत्र समाप्त। अचीर्तनां मूर्तनां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो। दक्ष्मारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितृनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्य सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तानां मूर्तानां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्ष्मारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितृनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्य सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तानां मूर्तानां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्ष्मारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां। सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितृनप्सुदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम् अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः इति पितृस्तोत्र समाप्त। अचिर्तनां मूर्तनां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितृनप्सुदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम् अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः इति पितृस्तोत्र समाप्त। अचिर्तनां मूर्तनां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितृनप्सुदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा। धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तानां मूर्तानां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तानां मूर्तानां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान्। अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयः सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यत मानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तनां मूर्तनां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितृनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयः सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यत मानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तनां मूर्तनां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितृनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयः सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः। सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामेहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तानां मूर्तानां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायोरग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्य सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामेहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तानां मूर्तानां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायोरग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च। योगेश्वरे भयसदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामेहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तानां मूर्तानां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयसदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामेहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तानां मूर्तानां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयसदा नमस्यामि। कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामेहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तानां मूर्तानां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वाय्वग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामेहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तानां मूर्तानां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वाय्वग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे। करिष्ये। सोमधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामेहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः। नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तनां मूर्तनां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितृनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्य सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामेहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः। नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तनां मूर्तनां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितृनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्य सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामेहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तानां मूर्तानां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितृनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामेहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त। अचिर्तानां मूर्तानां पितॄणां दीप्तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितृनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुवग्न्योर्भसस्तथा धावा पृथिवो वयोश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रन् नमस्यहं कृताञ्जलिः। प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरे भयश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि। ब्रह्मणे योग चक्षुषे सोमधारान् पितृगणान् योगमूर्ति धरांस्तथा नमस्यामि तथा सोमं पितरं जगतामेहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनमहम्। अग्निशोमयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोम सूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु सदा भुजाः। इति पितृस्तोत्र समाप्त।